दशमस्कन्धः अथ पञ्चचत्वारिंशोऽध्यायः 45th chapter श्रीशुक उवाच विदुरौ उपलब्धार्थं विदित्वा पुरुषोत्तमः आबोधिति निजामायाम् जनमोहिनी पितरा वेद्य सात्वतर्षभः वनतः प्रीणन् अम्बकातेति सादरम् आस्मत्तो युवयोस्तात् नित्योत्कण्ठितयोरपि बाल्यपौकण्डकैशोराः पुत्राभ्याम् अभवन् क्वचित् दैव हतयोः वासो नो भवदन्तिके बाला पितृगेहस्था विन्दन्ते लालितामुदम् सर्वार्थसम्भवो देहः जनितः पोषितो यतः नतयोर्याति निर्वेशम् पितृमध्यः शतायुषा यस्तयोरात्मजः कल्प आत्मना च धनेन च वृत्तिं न दध्यातं प्रेत्य समां खादयन्ति हि
संखादयन्तिः मातरं पितरं वृद्धम् मातरं पितरं वृद्धम् भार्यां साध्वीं सुतं शिशुम् भार्यां साध्वीं सुतं शिशुम् भार्यां साध्वीं सुतं शिशुम् पुरुं विप्रं प्रपन्नं च पुरं विप्रं प्रपन्नं च पुरं विप्रं प्रपन्नं च कल्पो विप्रच्वसंवृतः कल्पो बिभ्रत्स्वसंवृतः कल्पो बिभ्रत्स्वसंवृतः मातरं पितरं वृद्धं भार्यां साध्वीं सुतं शिशुम् पुरं विप्रं प्रपन्नं च कल्पो बिभ्रत्स्वसंवृतः कन्यावकल्पयो कंसात् आवकल्पयोः कंसात् कन्यावकल्पयोः कंसात् नित्यमुद्विग्नचेतसो नित्यमुद्विग्नचेतसो मोघमेते व्यतिक्रान्ता मोघमेते व्यतिक्रान्ता मोघमेते व्यतिक्रान्ता विगता वामनर्चतोः वामनर्चतोः दिवसा वामनर्चतोः तन्नावकल्पयोः कंसात् नित्यमुद्विग्नचेतसोः मोघमेते व्यतिक्रान्ता दिवसा वामनर्चतोः क्षन्तुमर्हतस्तात् क्षन्तमर्हतस्थात तक्षन्तमर्हतस्थात आकर्णौ परतन्त्रयोः मातर्नौ परतन्त्रयोः मातर्नौ परतन्त्रयोः कुर्वतोर्वां शुश्रूषाम् कुर्वतोर्वां शुश्रूषा कुर्वतोर्वां शुश्रूषा चित्तयोर्दुर्हृदा वृशम् निष्ठयोर्दुर्हदाभृशम् निष्ठयोर्दुर्हदाभृशम् तक्षन्तमर्हतस्तात् मातर्नौ परतन्त्रयोः अकुर्वतोर्वां शुश्रूषा निष्ठयोर्दुर्हदाभृशम् हीरये नमः।